श्री गुरुभ्यो नमः. नेक्स्ट भूषणसारः स्फोटनिर्णयः प्रभावव्याख्या. अत्र स्फोटवादिनः वैयाकरणाः शब्दनित्यत्व अनित्यत्वविषये वैयाकरणाः किं वदन्ति, ते कीदृशाः स्फोटवादिनः इति आरम्भे एव उक्तं. शब्द अनित्यत्ववादिनां मते दोषः उच्यते. शब्दानित्यत्ववादिनाम् अनन्तवर्णानन्त्यात् तद्वारा तदेव त्वया उक्तं किल. दोषः विद्यते तत्र, परन्तु कथञ्चित् पठामि अहं. तद्ध्वंसप्राग्भावकल्पनम् इत्युक्ते यदि शब्दाः अनित्याः तर्हि तस्मिन् पक्षे किं भवति, अनन्ताः वर्णाः भवन्ति. शब्दशब्देन प्रथमं तावत् अनित्यत्ववादिनां पक्षे शब्दः इत्युक्ते ध्वनिः एव किल. प्रथमं नैयायिकाः वैशेषिकाः ध्वनिः अनित्यत्वे किं भवति, अनन्तवर्णाः वर्णाः अनन्ताः भवेयुः. किं कारणम्, इदानीं मया उच्चार्यमानः आ तावत् अनित्यः इत्युक्ते तदनन्तरं पुनः मया आ इत्युच्यते, पुनः मया आ इत्युच्यते, अथवा अस्मिन्नेव क्षणे अन्येन आ इत्युच्यते. तर्हि अनन्ताः वर्णाः इति स्वीकर्तव्यम्. एकः अकारः इति न, अपि तु अनेके अकाराः. वर्ण शब्द अनित्यत्वपक्षे अनेके वर्णाः इति अनन्तवर्णानां कति वस्तुतः कति अकाराः इत्युक्ते तत्र किं गणनमेव संख्या एव नास्ति इति वक्तव्यम्. अनन्तवर्ण आनन्त्य तद्वारा इति उच्यते. तत् कथं प्रयोगः इति न, तद्वारा इत्येव वदामि. आनन्त्यात् अनन्ताः वर्णाः इत्युक्ते अनन्त्यात् हेतोः तद्वारा तद्ध्वंसप्रागभावकल्पनम् इत्युक्ते यदि कश्चन वर्णः अनित्यः तर्हि अकारः इदानीं नववादने उत्पन्नः, एकाधिकनववादने तस्य ध्वंसः अथवा द्व्यधिकनववादने तस्य ध्वंसः जातः इति वक्तव्यं. तदनन्तरं पूर्व इत्युक्ते एकोननववादने तस्य किं स्वीकर्तव्यं, प्रागभावः स्वीकर्तव्यः. वर्णस्य अकारप्रागभावः भवेद्वा न वा, कस्मिन् समये, प्राक्, एवञ्च उत्पत्तेः प्राक् तद्ध्वंस तत्प्रागभाव इत्येव किल वक्तव्यं. तद्ध्वंस तन्नड तत्र अकारस्य प्रागभावः कल्पनीयः, अकारस्य ध्वंसः अपि कल्पनीयः, नाम स्वीकर्तव्यः. सर्वस्यापि अनित्यवस्तुनः एतद् भवति किल, कल्पनं स्वीकर्तव्यम् इत्यर्थः. अवगतं वा. तदेव उक्तवान्. एकाधिकनववादने ध्वंसः, एकोननववादने किं प्रागभावः इत्येवं एतत् सर्वं स्वीकर्तव्यं. तद्ध्वंस प्रागभावकल्पनम् एकं गौरवं. पदादीनां बोधकत्वसिद्धये तत्प्रयोजकसंस्कारस्मृतिस्वीकारे. तदनन्तरं परन्तु लोके पदादिभिः एव अस्माकं किं भवति, बोधः भवति. पदादयः, पदं वा भवतु वाक्यं वा भवतु, एतदेव बोधकम् इति. यदि पदानाम् अवयवाः वर्णाः शब्दाः अनित्याः तर्हि पदं न सिद्ध्यति. तद्वदेव वाक्यमपि न सिद्ध्यति. परन्तु पदमेव बोधजनकम् इति निरूपणीयम्, अनुभवः विद्यते. तदर्थं किं कर्तव्यम् इत्युक्ते तत् बोधकत्वसिद्धये, पदस्य बोधकत्वसिद्धये तद्वत् वाक्यस्य बोधकत्वसिद्धये तत्प्रयोजकसंस्कारः केनापि प्रकारेण इत्युक्ते कथं, तत्र संस्कारः इतः पूर्वं कश्चन पक्षः उक्तः. ग औ ह इति विद्यते किल.
एतत् क्रमम् आधारीकृत्य सर्वोऽपि वर्णः क्रमशः एकम् एकं संस्कारम् उत्पादयन्ति। इत्युक्ते प्रथमक्षणे गकार अनुभवः भवति, तेन गकारसंस्कारः, गकारविषयकसंस्कारः। द्वितीयक्षणे औ इति अनुभवः, तद्विषयक औ इति अनुभवः, तद्विषयकसंस्कारः। तृतीयक्षणे विसर्ग अनुभवः, तद्विषयकसंस्कारः। एवञ्च अनुभवैः किं भवति, संस्कारः भवति। तदनन्तरं किं भवति, स्मृतिः भवति। कस्य स्मृतिः, पदस्य स्मृतिः, यथा अथवा किं व्यवधानं विना गौः गच्छति इत्युक्ते गौः इत्यस्य चरति इत्यस्य गच्छति इत्यस्य च मध्ये व्यवधानं विद्यते। गौः इत्यत्र विद्यमानविसर्गस्य गच्छति इत्यत्र विद्यमानगकारस्य च मध्ये व्यवधानं विद्यते, परन्तु गौः इत्यत्र गकारस्य औकारस्य विसर्गस्य च मध्ये वर्ण अभावरूपव्यवधानं नास्ति। गौः गच्छति इत्युक्ते गौः इति विसर्गकथनानन्तरं गच्छति इत्यत्र किं भवति, वर्ण अभावरूप तादृशव्यवधानं विद्यते, परन्तु गौः इत्यत्र व्यवधानमेव नास्ति। अतः व्यवधानं विना यत्र वर्णानाम् अनुभवः, यत्र गौः इत्यत्र गकार उकार विसर्गाणां व्यवधानं विना किं भवति, अनुभवः भवति, तेन संस्कारः भवति। तादृशसंस्कारविषयीभूत वर्णानां तावत् एकपदत्वं, समानपदघटितत्वम्, एवं रीत्या अस्माकं संस्कारः। तदनन्तरं पदस्मृतिः। कथं स्मृतिः, गौः इति पदस्य स्मृतिः। स्मृत्या तावत् गौः इत्यस्य किं भवति, बोधजनकत्वं भवति। अस्माकमपि गौः इत्युक्ते साक्षात् गकार उकार विसर्गाणां न बोधकत्वम्, अपि तु एवं स्फोटविषये वदामः, तद्वत् तत् स्मृतिः इति अङ्गीकुर्मः। अस्मिन् पक्षे इदण्ड पठितुं अस्माभिः तत्र स्फोटविषये यद्युक्तं तत् प्रयोजक इत्युक्ते किं, पदादिप्रयोजक संस्कार स्वीकारः, तद्वत् स्मृतिस्वीकारः। तदानीमेव किं भवति, पदम् इति एकं विद्यते, वाक्यम् इति एकं विद्यते इति वक्तुं शक्नुवन्ति के शब्द अनित्यत्ववादिनः इति महद्गौरवम्। अवगतं वा? समानमेव। पश्यतु, प्रथमं तावत् वैशेषिकाः नैयायिकाः इति आरम्भे तावत् एतत् सर्वं न उक्तं किल। तत्र सर्वत्र शब्दः इत्युक्ते ध्वनिः एव, सर्वं समानमेव। तथा एव किल। तत् पुनः एकवारं पठतु, स्मारयतु। किं, कस्य पक्षे, नैयायिकपक्षे वैशेषिकपक्षे च तादृशभेदः न उक्तः। तदनन्तरं किं मीमांसकवेदा तेषां पक्षे एव एतत् सर्वं। स्फोटवादिनः वैयाकरणः शब्दानित्यत्ववादिनाम् अनन्तवर्णानन्त्यात् तद्वारा तद्ध्वंस प्रागभावकल्पनं पदादीनां बोधकत्वसिद्धये तत्प्रयोजक संस्कार स्मृतिस्वीकारे च महद्गौरवम् एवं दोषः। एवं मीमांसकादीनां मते वर्णानां विभुत्व नित्यत्वस्वीकारे यद्यपि अनन्तवर्ण तद्ध्वंस प्रागभाव अकल्पनया वर्णानित्यत्ववादिनः अपेक्षया लाघवं वर्तते तदनन्तरं तादृशनैयायिकवैशेषिकानाम् अपेक्षया मीमांसकादीनां मते तावत् तादृशगौरवं नास्ति, किञ्चित् लाघवम् अस्ति। मीमांसकादीनाम् इत्युक्ते मीमांसकाः वेदान्तिनः सांख्याः योगिनः, तेषां मते वर्णानां विभुत्वनित्यत्वस्वीकारः, विभुत्वं स्वीक्रियते, नित्यत्वं स्वीक्रियते। एवं च किं न भवति, इदानीं तावत् इदानीं विभुत्वस्वीकारात् अनन्तत्वं नास्ति। विभुत्वं नाम अत्रापि अकारः, अत्र अस्मिन् प्रकोष्ठेपि अकारः
तस्मिन् अन्यत्र प्रकोष्ठेपि अकारः बहुत्र अकारः युगपत् भवितुम् अर्हति किं कारणं सः अकारः विभुः सर्वव्यापी अतः नित्यत्वस्वीकारः नित्यत्वस्वीकारात् किं न भवति ध्वंसोपि ध्वंसस्य ध्वंसकल्पनं प्रागभावकल्पनम् इति नास्ति यद्यपि अनन्तवर्ण तद्ध्वंस प्रागभाव अकल्पनया कल्पना नास्ति अतः वर्णानित्यत्ववादिनः अपेक्षया लाघवं वर्तते तथापि दोषः कः दोषः नवस्वराणां त्रयस्त्रिंशद्व्यञ्जनानां विसर्गादीनां च नित्यत्वेन स्वीकरणे तेषां पक्षे नवस्वराणां स्वराः तावत् नव कथम् अ इ उ ऋ ल ए ओ ऐ औ माहेश्वरसूत्रेषु ये सन्ति ते एव वर्णाः ते एव स्वराः एवञ्च अ इत्युक्ते तत्र आ कथम् इत्युक्ते द्रुतं विलम्बितम् इत्येतत् सर्वम् उक्तम् एवञ्च अत्वमेव आत्वम् इति मया उक्तम् इति आत्वम् इति नाङ्गीकुर्वन्ति ते अत्वम् इत्युक्ते अत्वजात्याक्रान्तः अत्वजातिविशिष्टः एव आकारः अपि सत्यं सत्यं तद् धर्म विशिष्टः एव दीर्घः आकारः अपि एवञ्च सर्वम् इत्युक्ते एकः वर्णः इत्युक्ते अष्टादशधा तस्य प्रतीतिः तावत् कथम् इत्युक्ते व्यञ्जकधर्मापेक्षया व्यञ्जकनिष्ठधर्मापेक्षया व्यञ्जकः नाम कः स एव ध्वनिः इति उक्तम् एवञ्च नवस्वराणां स्वीकारे किं गौरवं त्रयस्त्रिंशद्व्यञ्जनानां तत्र पश्यतु कवर्गादयः पञ्चवर्गाः तर्हि पञ्चविंशतिः वर्णाः याव राल न श साः इति अष्टौ तर्हि मिलित्वा त्रयस्त्रिंशत् एवञ्च अस्मिन् पक्षे यथा वा तन्त्रशास्त्रेषु ळ इति एकः अङ्गीक्रियते सः नास्ति क्ष इति एकः अङ्गीक्रियते सोऽपि नास्ति इदानीं पश्यतु इदानीम् अस्मिन् पक्षे प्रसङ्गात् अस्माभिः वर्णभेदः अस्ति तत्र इति उक्तं किल इदानीं त्रयस्त्रिंशत् व्यञ्जनवर्णाः तैः साकं यदि नवस्वराः तर्हि किं भवति इदानीं त्रयस्त्रिंशत् तेन साकं नव इत्युक्ते 42 द्विचत्वारिंशदेव वर्णाः अस्मिन् पक्षे अत्र आकार 42 द्विचत्वारिंशत् आकार ईकार ऊकार ऋकाराणां चतुर्णां योजनेन किं भवति 42 + 4 46 भवति सत्यं वा तदनन्तरं तावत् लकारस्य योजनं तान्त्रिकैः क्रियते लकारस्य तदेव लू दीर्घः 47 भवति तदेव जय माहेश्वरसूत्रे लकारः अस्ति किल तर्हि तावत् यदि ह्रस्वः अङ्गीक्रियते तर्हि दीर्घः योजनीयः तत्र तावत् ह्रस्वः अस्ति एव प्लुतः एव नास्ति इति अस्माकं शास्त्रे उक्तम् एवञ्च प्लुतः अस्ति दीर्घः नास्ति इति अङ्गीकुर्मः लकारस्य दीर्घः अङ्गीक्रियताम् एकस्मिन् पक्षे पुनः वदामि वा नव प्रथमं तदनन्तरं त्रयस्त्रिंशत् व्यञ्जनानि व्यञ्जनैः साकं नवस्वराणां योजनेन किति का संख्या भवति 240 नवस्वराः इति पक्षे तावत् दीर्घादयः न स्वीकृताः अतः आ इ उ ऋ इति ल ए ऐ ओ इति नास्ति एवञ्च एतेषां चतुर्णां योजनेन किं भवति 46 षट्चत्वारिंशत् भवन्ति तदनन्तरं तावत् अनुस्वारः विसर्गः इति उभयोः स्वीकारः तदनन्तरं किं भवति 48 भवति 48 अष्टचत्वारिंशत् वर्णाः इति प्रसिद्धिः विद्यते 48 इति
तदनन्तरं तान्त्रिकाः किं कुर्वन्ति तत्र तावत् लृकारं दीर्घं लृकारं योजयन्ति तदानीं किं भवति 49 भवति 51 भवति बहुभिः तान्त्रिकैः 51 स्वीक्रियते तदनन्तरं कैश्चित् तान्त्रिकैः ला इति स्वीक्रियते तदानीं 50 केचन किं कुर्वन्ति क्ष इति पृथक् वर्णः इति तेषां तान्त्रिकानां मतं तावदेव वक्तव्यं तदानीम् 51 एवञ्च 51 वर्णाः इति एवं रीत्या वर्णानां तावत् वृद्धिः भवति तद् अस्माभिः स्वीकर्तव्यम् अस्माभिः ज्ञेयं 50 वर्णभेदैः विहितवदनदोः पादयुक् इत्येवं सरस्वत्याः एकः श्लोकः तत्र 50 वर्णभेदैः इति अस्ति तर्हि क्ष इति त्यज्यतां सः जो संयुक्तवर्णः इति परन्तु तस्य आकृतिः भिद्यते तस्य लिपि आकृतिः तावत् भिद्यते एवमस्ति एवञ्च अत्र किं 50 वर्णभेदैः इति स्वीकारपक्षे संस्कृतव्याकरणापेक्षया किम् अधिकतया स्वीक्रियते इति पृष्टे संस्कृतव्याकरणापेक्षया किम् अधिकतया स्वीक्रियते इति पृष्टे लकारस्य दीर्घलकारः अधिकतया स्वीक्रियते ला इति सः अधिकतया स्वीक्रियते किञ्च तयोः अपगमे किं भवति 48 भवति तत्रापि अनुस्वारस्य विसर्गस्य च पृथक् नैव स्थानं भवति यतः अनुस्वारविसर्गतुल्याः इतोपि त्रयः सन्ति अनुस्वारः विसर्गः उपध्मानीयः जिह्वामूलीयः यमः इति एते सन्ति अतः एते त्रयः यथा वा वर्णेषु न अन्तर्भवन्ति तद्वत् अनुस्वारः अपि त्यज्यतां विसर्गः अपि त्यज्यताम् इत्युक्ते किं भवति 46 भवति तत्र किं भवति दीर्घः आकारः दीर्घ इ आ इ ऊ ऋ इति तेषामपि त्यागः भवतु किं कारणम् इत्युक्ते आ इति त्यज्यते किल एवं तस्य प्लुतः अपि त्यज्यते अस्माभिः अ ओ आ इति तावत् वस्तुतः वक्तव्यं दीर्घः आकारः त्यज्यते प्लुतः अपि अस्माभिः त्यज्यते तद्वत् दीर्घाः अपि त्यज्यन्ताम् इत्युक्ते किं भवति 42 भवति एवञ्च तदेव अत्र उच्यते एतेषां मध्ये कोऽपि त्यक्तुं न युक्तः मूलवर्णाः एते अत्यन्तम् आवश्यकाः एव तर्हि एतेषां चतुर्णां कुत्र आ इ ऊ ऋ इति एतेषु चतुर्षु अपि अत्वधर्मः विद्यते एतत् सर्वं तावत् अकारे एव दीर्घस्य प्लुतस्य च अन्तर्भावः दीर्घ ईकारस्य प्लुत ईकारस्य च ईकारे एव अन्तर्भावः इत्येवं वक्तव्यं चतुर्णाम् अन्तर्भावः उक्तः अनुस्वारः विसर्गः इत्यत् सर्वं तावत् मास्तु तदपि तद्वयं त्यज्यते तर्हि 48 भवति वा 48 तदनन्तरं तावत् ला विद्यते किल सः तावत् ल इत्य कुत्रापि लकारे एव तस्य अन्तर्भावः ला इत्यस्य अनन्तरं किम् उक्तं ल इति दीर्घः सः नास्ति एव इति स्वीकृत्य 50 न अपि तु 42 वर्णाः इत्येवं वर्णभेदः वस्तुतः ज्ञेयं संस्कृतभाषायां तावत् कति वर्णाः सन्ति इति विद्वांसः अपि न जानन्ति इति वदेयुः किं कारणं तत्र किञ्चित् मतभेदः विद्यते तदेव इदानीं तथापि नवस्वराणां 33 व्यञ्जनानां तदनन्तरं विसर्गादीनां च इति उक्तं तर्हि विसर्गादीनाम् इत्यत्र यत्यक्तं तत्सर्वं पृथक् पृथक् विसर्गः अनुस्वारः उपध्मानीयः जिह्वामूलीयः यमः तद्वत् कुत्रापि अग्निमि ईळे इति तत्र लकारः ला इति उक्तं किल तत्र लकारः तदनन्तरं किं लकारः सः त्यज्यते क्ष इति त्यज्यते एवञ्च एते अन्ततो गत्वा एते षड्वर्णाः अवश्यं षड् इत्युक्ते कति करेक्ट् 42 इदानीं के वस्तुतः सर्वथा ये त्यक्ताः इति पृष्टे लकारः दीर्घः त्यक्तः क्षकारः त्यक्तः 49 इति स्याद्वा षड्डेव किल முதல்ல 40 அப்போ எது இன்னும் ஒன்று விட்டுருக்கா ஏதோ ஒன்று திருப்பி விட்டுருக்கோமே
மறுபடியும் விட்டுருக்கா तत्र 42 इति विद्यते किल सत्यम् अन्यथा तत्र तस्मिन् पक्षे तावत् दीर्घाः स्वीकृताः अस्मिन् पक्षे तावत् इदानीं तावत् मया अनुस्वारः विसर्गः तदुभयं पूर्वं चिन्तितम् अनुस्वारः विसर्गः इति अनयोः पूर्वं 48 इत्यत्र अन्तर्भावः कृतः अतिरिक्ततया तावत् यमः जिह्वामूल्यः उपध्मानीयः इति त्रयाणां योजनं भवति अवगतं वा किञ्चित् लिखतु कः कस्मिन् पक्षे कः कः योज्यते इति लिखतु तर्हि विसर्गादीनां च नित्यानां स्वीकरणे यदि एते सर्वेपि नित्याः इति स्वीक्रियन्ते तर्हि तद्व्यञ्जकानां ध्वनीनां क्रमेण अभिव्यक्तिमता प्रत्येकवर्णेन अर्थ अबोधात् सकलोच्चारणानन्तरं बोधदर्शनात् संहत्यकारितोपपत्तये तत्प्रयोजकभावनाख्यसंस्कारस्मृतिकल्पने च गौरवात् सर्वानुभूतपदवाक्यादीनां मिथ्यात्वकल्पनस्य अनुचितत्वाच्च तन्मतं चिन्त्यं तत्र कः दोषः इत्युक्ते सत्यं यद्यपि एते नित्याः इति नाम्ना स्वीकारः अस्ति तथापि तद्व्यञ्जकानां ध्वनीनां क्रमेण अभिव्यक्तिमता तदेव किल तद्व्यञ्जकानां अन्यत्र विद्यते स्वीकरणे तद्व्यञ्जकानां ध्वनीनाम् इत्युक्ते एतादृशवर्णानां व्यञ्जकाः ध्वनयः ध्वनिभिः एव व्यञ्जकाः इति अस्मिन् पक्षे तद्व्यञ्जकानां ध्वनीनां क्रमेण अभिव्यक्तिमता क्रमेण अभिव्यक्तिमता प्रत्येकं वर्णेन तत्र वर्णेन इत्यत्र अन्वयः क्रमेण अभिव्यक्तिमता प्रत्येकवर्णेन एकैकोऽपि वर्णः कथमस्ति इत्युक्ते तत्र वर्णः अभिव्यक्तिमान् विद्यते ध्वनिभिः वर्णानाम् अभिव्यक्तिः कथं भवति क्रमेण भवति इत्युक्ते प्रथमध्वनिना प्रथमवर्णस्य अभिव्यक्तिः द्वितीयध्वनिना द्वितीयवर्णस्य अभिव्यक्तिः क्रमेण अभिव्यक्तिमता प्रत्येकवर्णेन एकैकेनापि वर्णेन अर्थबोधः न भवति त्वत्पक्षे किं कारणं क्रमेण एव प्रथमपक्षे यः दोषः स एव दोषः अस्मिन्नपि पक्षे प्रथमपक्षे ध्वनिः एव शब्दः वर्णः इति अङ्गीकृतं तत्रापि किं भवति क्रमेण तत्र क्रमेणैव एकैकस्यापि वर्णस्य अथवा ध्वनेः अवस्थितिः इति अयम् अंशः सर्वत्र मते तावत् तुल्यः एव विद्यते अतः यद्यपि ध्वनिना वर्णस्य अभिव्यक्तिः इति उच्यते तथापि क्रमेणैव तेषां गकार औकार विसर्गाणां क्रमेणैव अभिव्यक्तिः अतः तेषाम् एकैकस्मादपि वर्णात् बोधः न भवति तव पक्षेऽपि क्रमेणाभिव्यक्तिमता प्रत्येकवर्णेन अर्थबोधात् अर्थबोधः न भवति तर्हि किं भवति गकारः अभिव्यक्तः तव पक्षे गकारध्वनिः तेन ध्वनिना गकारवर्णः अभिव्यक्तः परन्तु अर्थबोधः न भवति गकारः किं वदति किञ्चित् तिष्ठतु औकारः अपि आगच्छतु इति वदति यदा औकारः आगच्छति तदानीं गकारः तावत् अनभिव्यक्तः तिरोहितः नश्यति इति मास्तु तिरोहितः भवति नित्यत्वात् इत्येवं किं भवति सकल उच्चारण अनन्तरं बोधदर्शनात् तर्हि सर्वेषाम् उच्चारण अनन्तरम् अस्माकम् अनुभवः कथम् अस्ति तत्र प्रथमक्षणे गकारः उच्चारितः द्वितीयक्षणे औकारः उच्चारितः तृतीयक्षणे विसर्गः उच्चारितः उच्चारणानन्तरं चतुर्थक्षणे बोधः जातः तर्हि पदादेव सकल उच्चारण अनन्तरं तावत् बोधः दृश्यते परन्तु अयं बोधः कस्मादागतः इति कोऽपि न जानाति किं कारणम् अयं बोधः चतुर्थक्षणे यः बोधः आगतः तं बोधं गकारः करोति वा न सः नष्टः सः सः तिरोहितः औकारः करोति वा सोऽपि तिरोहितः विसर्गः करोति वा सोऽपि तिरोहितः परन्तु एतेषां त्रयाणाम् उच्चारणसमाप्त्यनन्तरं बोधः भवति तर्हि बोधस्य कारणं किम्
तर्हि अस्माभिः एवम् अङ्गीक्रियते। तर्हि एतेषां त्रयाणाम् उच्चारणात् प्राक् बोधः न भवति। एतेषां त्रयाणाम् उच्चारणसमाप्त्यनन्तरमेव अथवा एतेषां त्रयाणाम् अभिव्यक्त्यनन्तरमेव बोधः भवति। परन्तु तादृशबोधः तावत् येभिः त्रिभिः साक्षादेव जातः इति स्वीकर्तुं न शक्यते। किं कारणम्? एते त्रयः अपि संहत्य नाम मिलित्वा, एते त्रयः मिलित्वा तादृशबोधरूपं कार्यं कर्तुम् एते न समर्थाः इति तावत् ज्ञायते। एवञ्च मध्ये अन्यः कश्चन त्वन्मते स्वीकर्तव्यम्। संहत्यकारितोपपत्तये एतेषां त्रयाणां मिलित्वा कार्यकारणत्व उपपत्तये यथा वा यागविषये यागस्य स्वर्गं प्रति कारणत्वसिद्धये तद्वत् अत्रापि संहत्यकारितोपपत्तये तत्प्रयोजकभावनाख्यसंस्कारस्मृतिकल्पने। एवञ्च तत्प्रयोजक इत्युक्ते तत्र बोधप्रयोजक बोधदर्शनात् इति विद्यते किल, अतः बोधप्रयोजक इत्युक्ते बोधं जनयति इति बोधं प्रति कारणं किं भवति? भावनाख्यसंस्कारः। संस्कारः तस्मिन् पक्षेपि कश्चन संस्कारः स्वीकृतः, तव पक्षेपि कश्चन संस्कारः स्वीक्रियते। तस्मिन् अयं भेदः। तस्मिन् पक्षे ध्वनयः अनित्याः, अनित्यैः ध्वनिभिः तावत् संस्कारः भवति। इदानीम् अनित्यध्वनिभिः एतेषां नित्यानां वर्णानां त्रयाणाम् अभिव्यक्तिः भवति, तदनन्तरं तद्वारा संस्कारः भवति इति त्वया अङ्गीकर्तव्यं। स च संस्कारः किमित्युच्यते तव मते? भावना इत्युच्यते। तत्प्रयोजकभावनाख्यसंस्कारस्मृतिकल्पने। संस्कारः संस्कारजन्यं ज्ञानं स्मृतिः। एवञ्च संस्कारः कश्चन अनुभवः कश्चन स्वीकर्तव्यः एव। इदमपि स्थापयतु। अनुभवः यदा इदानीं तावत् इदानीं घटविषयकज्ञानं भवति, घटविषयक अनुभवः। तस्मिन् अनुभवे सम्पूर्णः घटः विषयः भवति। यदा तावत् अहं घटं पश्यामि तदानीं सम्पूर्णं घटं पश्यामि। एवञ्च सम्पूर्णः घटपदार्थः मम अनुभवस्य विषयः भवति। परन्तु गौः इत्यत्र यः अनुभवः, तस्मिन् अनुभवे सम्पूर्णः गौः इति शब्दः अनुभवविषयः न भवति, क्रमेणैव अनुभवविषयः भवति इति भेदः। अवगतं वा? एवञ्च प्रथमं गकारस्य अनुभवः, तदनन्तरम् औकारस्य अनुभवः, तदनन्तरं विसर्गस्य अनुभवः। एतेषां मध्ये इतरवर्णविषयक अनुभव अभावः अस्ति। यदा तावत् गकारस्य औकारस्य च अनुभवमध्ये ककार अनुभवः भवति तदानीं गौः इति स्मृतिः न भवति। येषां ध्वनीनां व्यवधानं विना किं भवति? तत्र अनुभवः भवति। अव्यवहित अनुभवविषय अव्यवहिततया अनुभवविषयीभूतानां वर्णानां अव्यवहिततया अनुभवविषयीभूतैः वर्णैः कश्चन संस्कारः जायते। तादृशसंस्कारेण किं भवति? कालान्तरे यदा स्मृतिः तदानीम् एकपदत्वेन स्मृतिः भवति इत्येवं व्याकरणाः किं वदन्ति अत्र? स्मृतिः भवतु। इदानीं यदि रक्तघटस्य अनुभवः तदानीं कालान्तरे स्मृतिः तावत् रक्तघटस्य एव स्मृतिः भवति। यदि पीतघटस्य अनुभवः तर्हि पीतघटस्य एव स्मृतिः। किम् एतेन भवति इत्युक्ते यादृशः अनुभवः विद्यते तादृशः एव स्मृतिः भवति। अनुभवः अन्यः, स्मृतिः अन्या इति कदापि न भवति। इदानीं तावत् तव अनुभवः कथमस्ति? गकारस्य अनुभवः पृथक् विद्यते, औकारस्य अनुभवः पृथक्, विसर्गस्य अनुभवः पृथक्। परन्तु एतैः त्रिभिः अनुभवैः कश्चन संस्कारः, तदनन्तरं तावत् यदा स्मृतिः तदानीं पदत्वेन स्मृतिः इति वदसि।
एतेषां का स्मृतिः पदस्मृतिः कुत्र पदत्वं स्मर्यते गकार उकार विसर्गेषु पदत्वं तावत् अस्माभिः स्मर्यते सत्यं परन्तु अनुभववेलायां त्रिषु पदत्वम् अनुभूतं वा त्वया एवञ्च अनुभववेलायां यत् अनुभववेलायां यत् पदत्वं नासीत् अनुभवविषयत्वेन तत् तावत् स्मृतिसमये स्मृतिविषयत्वं तस्य भवति इत्युक्ते कथं तत् इत्येव वैयाकरणः तत्र आर्टिकल् वा तदेव वाक्यविषये एवं पदविषये अस्माभिः उक्तम् एवं वाक्यविषये यादृशः अनुभवः तादृश एव स्मृति सत्यं गौः इत्यत्र गकारविषयकः अनुभवः जातः तदनन्तरं स्मृतौ तावत् विषयत्वेन इदं तत्र तावत् गौः इत्यत्र पृथक् पृथक् त्रयः अनुभवाः यदि त्रयः अनुभवाः स्मृतिः तावत् त्रिविधा तिस्रः स्मृतयः तिसृषु स्मृतिषु एतेषां पृथक् पृथगेव विषयत्वं क्रमेऽपि दोषः तत्र तावत् अनुभवस्मृतिविषये एवं दोषः क्रमे इत्युक्ते यादृशक्रमेण अनुभवः तादृशक्रमेण एव स्मृतिः इति नास्ति अनुभवविषये एव इदानीं चर्चा कृता अनुभवक्रमविषये तावत् यादृशक्रमेण अनुभवः तादृशक्रमेण एव स्मृतिः इति नास्ति तत्र किं प्रमाणम् अस्माकम् अनुभवः प्रमाणं तथा वक्तव्यम् ध्वनीनां क्रमेण अभिव्यक्तिमता प्रत्येकवर्णेन अर्थाबोधात् सकलोच्चारणानन्तरं बोधदर्शनात् संहत्यकारितोपपत्तये तत्प्रयोजकभावनाख्यसंस्कारस्मृतिकल्पने तस्य संस्कारस्य नाम किं भावना इति इतः पूर्वं भावना इति इदानीमेव इदं प्रथमतया वयं पश्यामः पूर्वं तावत् सः शब्दः नागतः भावनाख्यसंस्कारस्मृतिकल्पने च गौरवात् सर्वानुभूतपदवाक्यादीनां मिथ्यात्वकल्पनस्य अनुचितत्वाच्च तदनन्तरं किं तदानीं इदानीं तावत् मया कथनवेलायाम् अन्यथा उक्तं पदम् इति किञ्चित् नास्ति इति मीमांसकादीनां मते वक्तव्यं यतः इदानीं मया यदुक्तं तदेव इदानीं वैयाकरणाः वदेयुः इति मया उक्तं किल तदेव पदस्य अनुभवः नास्ति पदस्य स्मृतिः न भवति इदं कश्चन भेदः पश्यतु गकार औकार विसर्गादीनां पृथक् पृथक् अनुभवः गकारानुभवः विसर्गानुभवः औकारानुभवः विसर्गानुभवः मध्ये तावत् व्यवधानं नास्ति एतादृशरीत्या संस्कारः भवति तथा स्मृतिः तत्र वर्णानां तावत् पृथक् पृथक् संहत्य उपकारकत्वं न सिद्ध्यति किं कारणं ते एव क्षणिकाः तथापि स्मृतिविषयीभूताः एते तावत् स्मृतिविषयत्वं यदा तेषां भवति तदानीं तावत् तेषां किं भवति स्मृतिविषयत्वेन नित्यत्वं भवति अवगतं वा स्मृतिविषयत्वेन नित्यत्वं भवति स्मृतिविषयत्वं वर्णानाम् इदानीं पश्यतु अनुभवः अस्ति नववादने यः अनुभवः तस्मिन् अनुभवे केवलं गकारः एव विषयः भवितुम् अर्हति किं कारणं गकारः क्षणिकः एकोननववादने यः अनुभवः तस्मिन् अनुभवे औकारः एव विषयः भवितुम् अर्हति किं कारणम् औकारः क्षणिकः तदनन्तरं तावत् द्विनिमेषाधिकनववादने यः अनुभवः तदानीं तावत् विसर्गः एकः एव विषयः किं कारणं सः विसर्गः तदानीमेव अनुभवविषयः किं कारणम् इत्युक्ते सः तदनन्तरं तावत् क्षणस्थायी सः इदानीं यः अनुभवेन यः संस्कारः जातः तेन संस्कारेण कालान्तरे या स्मृतिः सा स्मृतिः विद्यते किल तस्यां स्मृतौ एते सर्वेपि गकाराः बहुकालं भवितुमर्हन्ति इत्युक्ते अस्मिन् दिने मम गौः इति त्रयाणां वर्णानाम् अनुभवः जातः 10 दिनानन्तरम् एतद्विषयकस्मृतिः भवति वा न वा भवति 100 दिनेभ्यः परं भवति एवं च या स्मृतिः किञ्च स्मृत्या एव पृथक् पृथक् अनुभूतानां वर्णानां पृथक् अनुभूतानां विषयाणां स्मृतौ तावत् एकस्यां स्मृतौ आनयनं तावत् मम भवति इति वदन्ति इदानीं वदामि अहं समापयामि इदानीं
गकारविषयक अनुभवः अन्यः एव, औकारविषयः अनुभवः अन्यः एव, विसर्गविषयः अनुभवः अन्यः एव। एवञ्च कालान्तरे यदा स्मृतिः भवति तस्यां स्मृतौ किं स्मरति? गकारं स्मरति, औकारं स्मरति, विसर्गं स्मरति। एतान् त्रीन् मेलयित्वा न स्मरेद्वा? स्मर्तुं शक्नोति सः, अवगतं वा? यद्यपि अनुभवः पृथक् पृथक् जातः, स्मृत्यारूढत्वेन एतेषां युगपद उपपत्तिः भवत्येव. நான் அதை இமேஜின் பண்ணுறோன்னு சொன்னால் பாரு. ஏன்னா இவன் பண்ண தனித்தனியாக पृथक् पृथक् अनुभूतानां विषयानां तावत् एकस्मृत्यारूढत्वं तावत् मनुष्येन सम्भवति. मनुष्यः तथा कर्तुं शक्नोति. எல்லாத்தையும் ரீகால் பண்ணுறான், அப்போ கொண்டு வர முடியுன்றார் அது. அப்போ ஏவம் ச ஸ்மிருத்யாரூಢत्वेन रूपेण तेषाम् इत्युक्ते गकार औकार विसर्गाणां किं भवति? बोधकत्वं भवति. अवगतं वा? इदानीं तावत् पदम् इति एकस्य अङ्गीकारः मास्तु. पदमेव तत्र गौकार तत्र स्मृत्यारूढाः गकार औकार विसर्गाः कम्बुग्रीवादिमत् पदार्थविषयकबोधं जनयन्ति, परन्तु तेषां पदम् इति नाम मास्तु. पदम् इति नाम यदि मया अङ्गीक्रियते तदानीं त्वया कः किं पृच्छ्येत? अनुभवकाले पदम् इति अनुभवः अस्ति वा? न. तर्हि तावत् वर्णः पृथक् पृथक् एव अनुभवः. तर्हि पदात् बोधः इति कथनं न उचितं. स्मृत्यारूढैः गकार औकार विसर्गैः बोधः इति वक्तव्यं. चिह्नव्यत्यासं न. इदानीं कः दोषः तव पक्षे? लोके पदमिति एकं प्रसिद्धं विद्यते. प्रसिद्धं पदम् इत्येतत् त्वया त्यज्यते. लोके वाक्यम् इति प्रसिद्धं विद्यते, तत्तावत् त्वया त्यज्यते इति लोकविरोधः इति वदति. द्वितीयः हेतुः सर्वानुभूत. अहं वदामि किल, सर्व अनुभवभूत पद तद् अस्माभिरपि योजनीयं. सर्वेपि शास्त्रकाराः एवञ्च कश्चन एवम् अनुभवः विद्यते. सर्वेषां यः अनुभवः तान् सर्वान् अपि अनुभवान् मेलयित्वा अनुभवानां मध्ये कः विरोधः इति एकवारं किं चिन्तनीयं. सर्वानुभूतपदवाक्यादीनां मिथ्यात्वकल्पनं वाक्यं नास्ति, पदं नास्ति इति अनुचितत्वात्. यतः प्रथमं मम कथनवेलायां पदमिति ते अङ्गीकुर्वन्ति इतिवत् मया उक्तं. पदमित्यपि नाङ्गीकुर्वन्ति, स्मृत्यारूढानां तेषां तावत् साक्षात् बोधकत्वम् इतिवत् ते वदन्ति. परन्तु इदं वदन्ति अत्र कः दोषः भवति इत्युक्ते, एवम् अस्माकम् अनुभवः स्यात्. मीमांसकाभिमत एतादृशप्रक्रिया स्वीकारे सति कः प्रश्नः भवति इत्युक्ते, गौः इति पदं देवदत्तः गौः इति उच्चारयति, यज्ञदत्तः गौः इति पदं शृणोति. गौः पदमिति मास्तु, तत् शृणोति, तान् वर्णान् शृणोति, अथवा ध्वनिभिः अभिव्यक्तान् तान् वर्णान् तावत् शृणोति. तदनन्तरम् आम्, इदानीं मम पृथक् पृथक् गकार औकार विसर्गाणाम् अनुभवः अस्ति. एतदनन्तरम् अहं तावत् गकार औकार विसर्गान् स्मरामि. स्मृत्यारूढैः गकार औकार विसर्गैः एव मम कम्बुग्रीवादिमत् पदार्थ किं बोधः, सास्नालाङ्गूलादिमत् पदार्थ बोधः भवति. इत्येवम् अस्ति वा न इत्युक्ते, श्रुतात् ध्वनेः बोधः अथवा श्रुतेभ्यः ध्वनिभ्यः बोधः इत्येव स्यात्. श्रुतध्वनिभ्यः त्रीन् वर्णान्, श्रुतध्वनिभ्यः अभिव्यक्तान् त्रीन् वर्णान् अनुभूय तदनन्तरं तावत् तेषां त्रयाणामपि एकस्मृतिविषयत्वम् अस्ति इति कारणात् एकस्मृतिविषयत्वम् आपन्नैः तैः मम बोधः भवति इति नानुभवः. वस्तुतः गौः इति पदं शृणोमि, गौः इति पद अनुभवः अस्ति इत्येव. तत्र गौः इति पदस्मरणं भवति इति न. परन्तु एतादृशदोषः अस्माकमपि भवति.
इत्युक्ते इदानीं ध्वनिभिः स्फोटस्य अभिव्यक्तिः भवति, अभिव्यक्तात् स्फोटात् अर्थः बुध्यते इत्यपि अस्माकमपि न भवति। अस्माकं पक्षेपि दोषः। तत्र किं वदामः, ननु तादृश कारणम् अस्ति इत्येव सर्वैः अङ्गीकर्तव्यं। कारणज्ञाने जाते एव कारणविशेषज्ञाने इदमेव अयमेव कारणविशेषः इति कारणविशेषे ज्ञाते एव कार्यज्ञानं भवेत् इति न निर्बन्धः। एवञ्च गौः इति उच्चारयति, मम तावत् बोधः भवति। एवञ्च अनयोर्द्वयोर्मध्ये कोऽपि सम्बन्धः अस्ति। अनयोः इत्युक्ते ध्वनेः, श्रोत्रविषयीभूतस्य ध्वनेः मम यः बोधः जातः तादृशबोधस्य च मध्ये कोऽपि सम्बन्धः अस्ति। द्वारं किं? मीमांसकानां मते तावत् ध्वनिभिः शब्दानां वर्णानां नित्यानाम् अभिव्यक्तिः, अभिव्यक्तानां वर्णानां तावत् अनुभवः, तादृश अनुभवेन संस्कारः, संस्कारेण स्मृतिः, स्मृत्या तावत् स्मृत्यारूढैः तैः तावत् बोधः। एवञ्च स्फोटस्थाने तैः स्मृतिः इति एकम् अङ्गीक्रियते। स्फोट तत्र गकार औकार विसर्गैः कश्चन स्फोटः अभिव्यज्यते। अत्र तावत् स्मृतौ तेषां विषयत्वं भवति। तावदेव लोकः स्मृतिमपि लोकः न जानाति। न केवलं स्मृतिं, ध्वनिभिः नित्यवर्णाः अभिव्यक्ताः इत्यपि लोकः न जानाति। अनित्याः ध्वनयः अनित्यध्वनिभिः अनित्यध्वनिभ्यः, ध्वनिभिः वा ध्वनिभ्यः वा, ध्वनिभिः इत्येव अस्तु, अनित्यध्वनिभिः नित्यवर्णाः अभिव्यक्ताः इति न जानाति। नित्यवर्णानाम् अनुभवः न जानाति। अनुभवः अस्ति, तत्र नित्यवर्णाः विषयाः वा ध्वनयः विषयाः वा इति, ध्वनयः विषयाः इति जानाति। तत्रापि पक्षभेदः। ध्वनीनां साक्षात् विषयत्वं कश्चन पक्षः, साक्षात् विषयत्वं न भवति तेषां वायवीयत्वात् इति अन्यः पक्षः। एतत् सर्वं तावत् लोकः ज्ञात्वा एव। स्मृतिने मया एकम् उदाहरणम् उक्तम्। आपिल् तावत् न जानाति किमिति। तत्र वनं गतः, अतीव क्लान्तः, आपिल् इति फलं तावत् खादति। किञ्चित् कालानन्तरं तावत् तस्य शक्तिः आगता। एवञ्च ज्ञात्वा यदि खादति अज्ञात्वा यदि खादति तथापि शक्तिः भवेदेव। तद्वदेव अत्रापि। परन्तु कः भेदः इत्युक्ते इदानीं तेषां तावत् स्मृतिः अन्तरा विद्यते। स्मृतिः, अस्माकं तावत् स्फोटः विद्यते। स्मृतिः इति सर्वेषाम् अस्ति। स्फोटः इति पदार्थं कोऽपि न जानाति, परन्तु स्मृतिः नाम का इति सर्वोपि जानाति। एवञ्च स्मृतिः तावत् तत्तद्व्यक्त्या अङ्गीकर्तव्या। यदि ननु मम स्मृतिः नास्ति इति यदि कश्चन वदति तस्य स्मृतिः नास्ति एव। स्फोटविषये तथा नास्ति। स्फोटं ज्ञात्वा एव, स्फोटस्य ज्ञाने सत्येव पदार्थबोधः इति नियमः नास्ति, परन्तु स्मृत्यङ्गीकारे एव आं मम स्मृतिः जाता। ननु मम स्मृतिः न जाता इत्युक्ते स्मृतिद्वारा एव पदार्थ अनुभवः इति यत् मीमांसकाः वदन्ति तद् असाधु स्यात् इति भेदः. நான் ஒத்துக்கிறது நீ இல்லைன்னு சொல்கிற, நான் எது ஒத்துக்கிறனோ அதுவே எனக்கு தெரியாமல் வேலை பண்ணியிருக்குன்னு நீ சொல்கிற. ஸ்போட்டம்னா யாருக்குமே தெரியாது கண்ணுக்கு தெரியாமல் வேலை பண்ணுச்சுன்னு சொன்னால் ரைட்ரா. எல்லாருக்கும் தெரிஞ்ச ஒரு விஷயம் கண்ணுக்கு தெரியாமல் வேலை பண்ணிடுத்துன்னா ஒன்று அறியாமல் வேலை, அந்த மட்டும் அங்கே ஸ்மிருதின்ற ஒத்துக்கள் மட்டும் அங்கே கிளேஷம் இருக்குது. என்னென்னா யாருக்கும் ஸ்மரணம் இதானீம் மம பவதி மம ஸ்மிருத்தியாஜேவ போதாக பவதி இது நாஸ்தி. அதனால் அந்த வித்தியாசம் இருக்குது. ஏன்னா ஸ்மிருதி பிரசித்தா பதார்த்தா, அந்த ஒரு வித்தியாசம் இருக்குது. நிறைய இருக்குடா ஸ்போட்டத்துக்கு வண்டியாக புஸ்தகம் இருக்குது. நிறைய பேர் புஸ்தகம் இந்த விஷயத்தில் நிறைய பேர் எழுதியிருக்கா. பிராச்சீனால் மட்டும் இல்லை, வந்துட்டே இருக்குது. இது என்ன பண்ணுறதுன்னு தெரியல, ஏதோ சரியில்லைன்னு மட்டும் எல்லோரும் சொல்லிட்டா. லோகத்தில் அனுபவம் சப்தத்தை சொல்கிறான், அர்த்தபோதம் வர்றதுன்றது எல்லாம் பாமரால்லேருந்து எல்லாருக்கும் சித்தமான விஷயம். ஆனால் யோசித்து பார்த்தா அது சரியாக வரலையே.
அது ஒரு மேட்டர் தான், மேட்டர் இல்லாமலாம் இல்லை. இந்த காலத்தில் இருக்கவா சொன்னாலும் கூட அவள் அப்படி தான் சொல்லி ஆகணும். இப்போ என்ன பண்ணுறது, நீ ஒத்துண்டு கூட பிரக்கிரியையில் ஒரு சில விஷயங்களை விடுற மாதிரி ஆகிடுது. நான் சொல்ல பாரு, துவனி அனுபவம் வருது. அப்போ நீ என்ன பண்ணணும், அதை ஸ்மிருதிக்கு நீ ஒரு லட்சணம் சொல்லிருக்க பாரு, அந்த ஸ்மிருதி லட்சணத்தையே மாற்றிடணும். ஸ்மிருதி அப்படின்னாலே எப்படி வேணா இருக்கும், அது ஒரு இமேஜினேஷன் தான். அது ஸ்மிருதிக்கு வேறு மாதிரி சொல்லுது, ஊகம் மாதிரி தான் அது இல்லையா. ஸ்மிருதிக்கும் ஊகத்துக்கும் பெரிய வித்தியாசம் இல்லை அப்படின்னு கொண்டு வந்துட்டுனா அனுபவம் எப்படி வேணால் வரலாம். நீ இமேஜின் பண்ணி என்ன பண்ணுற, நீ உனக்கு அர்த்தபோதம் வருதுன்னு ஆதுனிகால் சொல்லிடலாம், தப்பு இல்லை. நமக்கு என்ன தெரியுமா, சம்பிரதாயம் வேதம் அப்போ வேதம் நித்தியம்னு ஒத்துண்டாதான் அதுலேருந்து வரக்கூடிய அர்த்தங்கள்லாம் சரிப்பட்டு வர முடியணும். நீ அதெல்லாம் அந்த துவனியெல்லாம் பொய்யுன்னு சொன்னால் வேத சப்தம் பொய்யுன்னு ஆகிடுது. அதுலேருந்து உனக்கு அப்போ இன்னொன்று என்ன தெரியுமா, எப்படி வேணால் இமேஜினேஷன் எப்படி வேணால் இருக்கலாம். ஸ்மிருதி இருக்குது பாரு, அனுபவ அனுரோதம் இருந்தால் ஸ்மிருதி இருக்கும். ஆனால் இமேஜினேஷன் ஊகம் இருக்குது பாரு, இது எப்படி வேணால் இருக்கலாம். அனுமானம் கூட உனக்கு கரெக்டாக வியாப்தி கரெக்டாக இருக்கணும். ஊகம்னு சொல்லிட்டு ஊகம் கல்பனம்லாம் சொல்லிட்டான்னு வச்சுக்கேன், என்ன கதை வச்சா சொப்னம் மாதிரி அது. அப்படி ஒத்துண்டா என்ன ஆகிடுதுன்னா, அவன் கடகான்னு கௌஹுன்னு சொன்னாலும் கூட, அவன் நதின்னு சொன்னாலும் கூட நீ தீனான்னு இமேஜின் பண்ணலாம்னு அது வரும். லௌகிகாலுக்கு அந்த கேள்வி வரும். திருப்பி அவளை என்ன பண்ணுவான், அப்படியும் வரலாம். ஆனால் பெரும்பாலும் லோகம் அதை ஏற்றுக்கிறதில்ல, அதனால தான் ஓயின்னு இருக்குன்னு சொல்லணும். அதை சாஸ்திரக்காரர் என்ன பண்ணுவான், அப்படின்னா எங்கேயாவது ஒரு இடத்துல வராதுன்னு சொல்லணும்ல. எல்லாரும் நதின்னு சொன்னால் ஜலம்ன்ற அர்த்தம் தான் வருது, தீனகான்னு சொன்னால் கருணா பாத்திரம் தான் அர்த்தம் வருது. நீங்கள் இமேஜினேஷன் அது ஒத்துன்ட்டேன்னா நான் மாற்றிக்கலாம். நான் மாற்றிட்டேன்னு நடத்துகிறமாயிடும். அவன் நதின்னு சொன்னாலும் நீ தீனகான்னு அர்த்தம் பண்ணால் தப்பு இல்லை அப்படின்னு ஆகிடும். சாஸ்திரக்காரால் ஏன் யோசிக்கிறான்னா, சும்மா மட்டும் யோசிக்கல, ரொம்ப கரெக்டாக கொண்டு இதெல்லாம் எங்கே தெரியுமா உபயோகப்படுறது உனக்கு, கோர்ட்டில் உபயோகப்படும். நீ ஒரு மாதிரி எழுதியிருக்க, அந்த எழுத்துக்கு இப்படி தான் அர்த்தம்னு இன்னொருத்தன் சொல்கிறான், அப்படி அர்த்தம் இல்லை இதுதான் வரும்னு நான் ஜஸ்டிஃபை. அப்போ வாக்கியத்துக்கு எப்படி அர்த்தம் பண்ணுறது, ஒரு பதத்துக்கு எப்படி அர்த்தம் பண்ணுறது, இந்த பிரக்கிரியை ஒத்துண்டாதான் அர்த்தம் அர்த்த நியமம் ஏற்படும். இல்லைன்னா அர்த்த நியமம் கண்ணாமன்னு நான் ஒரு மாதிரி உயில் எழுதி கொடுத்துருக்கேன், அதுக்கு வேறு மாதிரி கூட அர்த்தம் பண்ணலான்னு ஆகிடும். புரியுதா? அதனால் ஒரு கட்டத்துக்கு வரணுன்னா அவளையும் இவ்வளோ சிரமப்பட்டு அவளுடைய பாக்கிய ரூலுக்கு இடைஞ்சல் வரக்கூடாது. அவள் ஒரு ரூல் ஒத்துன்ட்ருக்கா, ஸ்மிருதினா என்னன்னு ஒத்துன்ட்ருப்பா, அதுக்கெல்லாம் விரோதம் வராமல் அவள் பண்ணிகிட்டே இருக்கா. சரியா? மித்யாத்வகல்பனस्य अनुचितत्वाच्च तन्मतं चिन्त्यम् அதுவும் चिन्त्यम् इत्युक्ते दोषः अस्ति इत्यर्थः. अतः अत्वकत्वादिधर्मवन्तः वर्णरूपाः ध्वनयः एव अर्थप्रत्यायकं स्वध्वनिरूपरूषितं कालत्रयाबाधितं शब्दब्रह्मेव व्यञ्जयन्ति वैयाकरणाः. इदानीं ध्वनयः सन्ति किल, ते एव ध्वनयः वर्णाः. पृथक् पृथक् मास्तु. अत्वकत्वादिधर्मवन्तः. अत्वं कुत्र विद्यते इत्युक्ते त्वया त्वं किं वदसि, अत्वं तावत् ते किं वदन्ति नैयायिकाः वैशेषिकाश्च, अत्वं तावत् ध्वनौ अस्ति इति ते वदन्ति. मीमांसकादयः चत्वारः किं वदन्ति, अत्वं कुत्र विद्यते इत्युक्ते वर्णे विद्यते, ध्वनिषु तावत् किमपि नास्ति. अत्वं कुत्र विद्यते, ध्वनि वस्तुतः अत्वं वर्णे एव, वर्णरूपस्य सत्यं. ध्वनिव्यङ्ग्यः यः वर्णरूपः शब्दः इति पदार्थः तत्र एव अत्वं विद्यते. वयं तत्र सर्वत्र दोषः विद्यते, अहं किञ्चित् वदामि. इत्युक्ते एते सर्वेपि सैण्टिस्ट्वत्. लोके सैण्टिस्ट् तान् विना अपि लोकव्यवहारः चलति, परन्तु केनापि क्रमेण लोकव्यवहारः नियमितः दृश्यते. यदि एतद् विद्यते ते तत्सर्वं विज्ञाय वदन्ति सैण्टिस्ट् जनाः. प्रतिदिनं तावत् मम उदरबाधा आगच्छति इति वदति. प्रतिदिनम् आगच्छति वा, तर्हि कार्यं विद्यते. किं कारणम् इति अयं न जानाति. सैण्टिस्ट् जनाः प्रतिदिनं डाक्टर् चिकित्सकाः वा प्रतिदिनं प्रातः कस्मिन् समये तत्र उत्थास्यसि इति पृच्छति. तदनन्तरं तावत् किं खाद्यते त्वया, जलं खाद्यते वा, सर्वं पृच्छति. तदनन्तरं तावत् एतदेव कारणं कारणं तावत् चतुर्थदिने एतदेव कारणम् इति चिकित्सकः वदति. तर्हि चतुर्थदिने एव कारणम् आगतं वा? कारणं बहुकालात् विद्यते. एवञ्च
प्रथमं चिकित्सकः प्रथमदिने गत्वा समीपे एतद् वदति तर्हि चिकित्सकः किं चिन्तयति यदि उदरबाधरूपं कार्यं विद्यते तर्हि किञ्चित् कारणं स्यात् किञ्चित् किं कारणविशेषं न जानाति कारणसामान्यं जानाति इत्युक्ते किमपि कारणं विद्यते तत् कारणं किम् इति कारणविशेषजिज्ञासा अवगतं वा सामान्यज्ञाने सत्येव विशेष वयं सर्वेपि किं वदामः उदरबाधा अस्ति वा उदरबाधायाः किञ्चित् कारणं स्यात् इत्येव तादृशस्मृतिरेव अस्माकम् उदरबाधा इत्येव वदामः வயிற்றுவலிக்கு என்ன காரணம் யோசிக்கக்கூடிய வயிற்றுவலின்னு சொன்னால் அதுக்கு ஒரு காரணம் இருக்கணுன்றதே சர்வஸ்யாபி காரியஸ்ய கிஞ்சித் யத்கிஞ்சித் காரணம் ஸ்யாத் இது தாதிருஷ வியாப்தி ஞானமேவ நாஸ்தி புரிஞ்சா அது இல்லாதனால தான் நம்ம திருப்பி பலனையே பார்த்துட்டுருக்கோம் இதுதான் எங்கே வருது லோகம் வரைக்கும் வந்துடுது இந்த அனுபவம் இருக்க லோகத்தில் நமக்கு ஏற்படக்கூடிய சுகதுக்கம் வரைக்கும் வந்து சுகதுக்கம் வருதுன்னா அப்போ சுகதுக்கத்துக்கும் ஒரு காரணம் இருக்கணும் கேள்வி கேட்டு அந்த சுகதுக்கத்துக்கு வைஷம்மி வித்தியாசத்துக்கெல்லாம் லோகத்தில் காரணம் என்ன சொல்கிறது அதை அன்றைக்கி சொன்னால் பாருந்த மகாவிஷ்ணுன்னு ஒருத்தன் பேசியிருக்கான் பாரு அவன் பேசுகிறவன் புண்ணியம் பாப்பம் தர்மம்னு சொல்லிட்டான் தப்புக்கு அப்படின்னா வேறு என்ன காரணம் இதே தாங்க கடைசியில் எல்லா மொத்தமும் என்ன வந்துடுது இந்த நம்ம அனுபவிக்கக்கூடிய சுகம் துக்கத்துக்கெல்லாம் ஒரு காரணம் உண்டு அப்போ காரணம் என்னவாக இருக்கும் இப்போ பார்க்கக்கூடியது எதையுமே காரணம்னு சொல்லவே முடியல அப்போ என்ன பண்ணுறது ஜன்மாந்தரம்னு ஒன்று ஒத்துக்கணும் அது ஒத்துண்டு ஜன்மாந்தரத்தில் பண்ணக்கூடிய புண்ணிய பாபங்கள் தான் காரணம்னு இருக்கணும்னு கொண்டு வந்து முடிக்கிறார் சாஸ்திரக்காரர் எல்லோரும் பெரும்பாலும் எல்லோரும் அதுதான் முடிக்கிறார் சரியா நாஸ்திகாலை தவிர अतः अत्वकत्वादि धर्मवन्तः के वर्णरूपाः ध्वनयः अழகா போட்டார் நீ வந்து ध्वनिன்னு சொன்னா ஒரு டவுட் வந்துருப்பது वर्णरूपाः वर्णः ध्वनिः इत्येतत् सर्वं एकमेव இங்கே என்ன பாருங்க சப்தத்தை அவர் யூஸ் பண்ணலை இல்லையா शब्दன்னு சொல்லலை ஏவ अर्थ प्रत्यायकं एते किं वदन्ति किं कुर्वन्ति इत्युक्ते शब्दब्रह्म व्यञ्जयन्ति शब्दब्रह्म तावत् अर्थब्रह्म शब्दब्रह्म इति द्विविधं ब्रह्म प्रपञ्चस्य कारणं विद्यते किल ब्रह्म तत्तावत् द्वेधा भवति अर्थरूपम् आब्जेक्ट् रूपं तदेव ब्रह्म शब्दरूपं तदेव ब्रह्म அப்போ ரெண்டு வேர்ட் அண்ட் என்ன சொல்லுவா வேர்ட் அண்ட் மெட்டீரியல் மீனிங் அண்ட் வேர்டா அப்படின்னு ரெண்டாக பிரியிறது சப்தா அர்த்தான்னு அதில் அர்த்த பிரம்மம் நித்தியம் இந்த அர்த்த பிரம்மத்தை அபிவ்யஞ்சயந்தி वर्णरूपाः ध्वनयः शब्दब्रह्म अभिव्यञ्जयन्ति शब्दब्रह्म नाम किं तदेव अर्थप्रत्यायकम् एवञ्च अर्थविषयकबोधं कः जानाति इत्युक्ते मध्ये विद्यमान अर्थब्रह्म एव शब्दब्रह्म एव इति एवञ्च शब्दब्रह्म अर्थब्रह्म विषयकज्ञानं जनयति யாரா இந்த வேலைலாம் பண்ணால் நடுவில் ஒருத்தர் உனக்கு கண்ணுக்கு தெரியாமல் இருந்திருக்கார் அதனை தெரிஞ்சுக்கணுன்ற அவசியம் இல்லையே புரியுறதா அப்போ இப்போ உனக்கு ஒன்றும் கிளேஷம் இல்லையன்றது வையாக்கரனாளுடைய பட்சம் உனக்கு किमपि कारणं विद्यते पामरः न जानाति भ्रान्त्या पामरः किं चिन्तयति ध्वनयः एव अर्थं प्रत्याययन्ति அப்படின்னு பாமராக एवं किं कारणम् अनवधानम् अथवा अज्ञानम् अथवा भ्रान्तिः ज्ञानं नास्ति किं ज्ञानं नास्ति तेषाम् इत्युक्ते एकैकोऽपि वर्णः क्षणिकः इति ज्ञानं तेषां नास्ति किमर्थं ते क्षणिकाः पृथक् पृथक् तेषाम् उत्पत्तिस्थानं पृथक् पृथक् प्रयत्नः अपेक्ष्यते अतः वर्णाः अनित्याः एव वर्णानां नित्यत्वस्वीकारे ध्वनिरूपवर्णानां नित्यत्वस्वीकारे एवं क्लेशः भवति एकत्र अध्यापनम् अन्यत्र अध्यापनं न भवति एवञ्च इदानीं संस्कृतमहाविद्यालये इयं कलाशाला इयं कक्षा प्रचलति तावत्सर्वं सर्वैः वर्णः न प्रयोक्तव्यः इर्रा अथवा सर्वत्र सिटी मध्ये एकः एव शौचालयः अस्ति यदि एकः अन्तर्गतः तर्हि बहिः सर्वैः अपि तूष्णीं स्थातव्यं समाप्त्यनन्तरमेव अन्तः विशेत् तद्वत् स्यात् तथा नास्ति अतः वर्णस्य नित्यत्वं नाङ्गीक्रियते अतः अनित्यत्वं यदि अनित्यत्वम् अङ्गीक्रियते तर्हि बोधं कः जने तादृश अज्ञानम् अस्ति इति कारणात् ज्ञानं नास्ति इति कारणात् एते एव
अर्थविषयकबोधं जनयन्ति इति। वस्तुतः एतैः वर्णैः अनित्यभूतैः स्फोटः कश्चन तावत् अभिव्यज्यते, क्रमेण अभिव्यज्यते, क्रमेण अभिव्यक्तः, अभिव्यक्तिः क्रमेण, सत्ता तावत् नित्यमेव। ब्रह्म कथं विद्यते? नित्यं विद्यते, तस्य तावत् अभिव्यक्तिः एव क्रमशः भवति। एवञ्च अभिव्यक्तः स्फोटः शब्दब्रह्म, स्फोटः इति शब्दः इतः परं नास् इतः परमेव आगमिष्यति। அந்த சப்தம் எடுத்தோன்னு சொல்லக்கூடாது, ஏதோ ஒன்றுன்னு தான் சொல்லணும். அந்த ஏதோ ஒன்றுக்கு நாம் கொடுக்குற பேர் வந்து ஸ்போட்டகான்னு சொல்லணும். எடுத்தோன்னே ஸ்போட்டகான்னா மனசு என்ன ஸ்போட்டம்னு என்னத்தையோ சொல்கிறானேன்னு வந்திருக்கோம். யாரோ ஒருத்தர் இருக்கணும்ல, அந்த ஒருத்தருக்கு ஸ்போட்டம்னு நாம் பேர் வச்சுருக்கோன்னு கொண்டு வந்து முடிக்கணும் சொல்லும்போது. ஆமாம் ஆமாம், அப்படி தான் சொல்லணும். அப்படி தான் சொல்லணும். அதனால் இவரும் அப்படி தான் கொண்டு தச்ச பிரம்ம கதம் அர்த்த பிரத்யாஜகம் வித்யதே கிஞ்சித் தச்ச ஸ்வரூபரூஷிதம் इत्युक्ते ध्वनयः सन्ति किल, इदानीं स्फोटः दर्पणवत् स्फोटम् अङ्गीकुर्वन्ति। दर्पणः एकः एव विद्यते। सुन्दरः कश्चन यदि पुरतः तिष्ठति तदानीं प्रतिबिम्बः अपि सुन्दरः अस्ति। वानरः यदि पुरतः तिष्ठति तदानीं तत्र दर्पणे तावत् वानरः, यदि गजः तिष्ठति तर्हि गजः। एवञ्च पुरतः यद्रूपं विद्यते तेन रूपेण रूषितः विद्यते सः दर्पणः। एवञ्च सर्वसमानः एव सः। तद्वत् स्फोटः अपि नित्यः विद्यते। यदि ग औ ह इति एवं रीत्या ध्वनिरूपवर्णाः सन्ति तदानीं तत्रापि ग औ ह इति तदनुकूलस्फोटः अभिव्यज्यते। एवञ्च एतैः स्फोटे विकारः न भवति। यथा वा प्रथमं तावत् सुन्दरः कश्चन कस्यचित् प्रतिबिम्बः इति कारणात् तत्र सौन्दर्यविकारः कुत्र दर्पणे, तदनन्तरं कुरूपः आगतः, कुरूपस्य प्रतिबिम्बः इति कारणात् तत्र कुरूप विकारः तथा नास्ति किल। परन्तु यद्विद्यते तस्य तथैव प्रतिबिम्बनं। तद्वत् यः अभिव्यञ्जकः ध्वनिः तस्मिन् यत् रूपं विद्यते, किं रूपं? कत्वम् अत्वम् इति। तादृशरूपेण रूषितः, वस्तुतः रूषितः न, रूषितः नाम तत्र किं संसर्गद्वारा विकारः नास्ति, विकारः इव यः विद्यते सः, तस्य किं रूषितत्वम् इति व्यवहारः। इदानीं कुरूपमनुष्येण दर्पणे कुरूपत्वं नागतं, परन्तु कुरूपत्वम् आगतमिव विद्यते। अत एव कुरूपस्य कुरूपत्वविशिष्टस्य प्रतिबिम्बनं भवति। अतः तदेव किं रूषितं, तद् स्वरूपरूषितम् इत्युक्ते ध्वनेः यत् रूपं तेन रूपेण रूषितम् इति स्यात्। रूषितम् इत्युक्ते कालत्रय अबाधितं शब्दब्रह्म। तत् कथं कालत्रयबाधितं न भवति। एवञ्च स्फोटः नित्यः, कालत्रय अबाधितः, विकारः न भवति। यतः रूप केवलं रूषितः एव भवति। शब्दब्रह्म तादृशब्रह्म व्यञ्जयन्ति एते, तदेव शब्दब्रह्म, तस्यैव शब्दब्रह्मस्य नाम किं? स्फोटः। किं कारणम् इत्युक्ते स एव स्फुटति अर्थः अनेन। पामरः किं चिन्तयति? गौः इति ध्वनिभिः एव अर्थबोधः भवति। अर्थानां स्फुटत्वं भवति। स्फुटति अर्थः, स्फुटति इति शब्दस्य बोधविषयी भवति इत्यर्थः। स्फुटति नाम अर्थः स्फुटति, पुष्पं विकसति, तद्वत् विकासः न भवति, परन्तु ज्ञानविषयः भवति। अनेन इत्युक्ते स्फोटेन एव हेतुना अर्थः किं भवति? बोधविषयः भवति। कः? गौः इति वदति। किञ्चित् कालं एकक्षणानन्तरं तावत् गोपदार्थविषयकज्ञानं भवति। इदानीं कार्यं ज्ञातं, ततः पूर्वं किम् अस्ति? कारणं, ततः पूर्वं किम् अस्ति? गौः इति ध्वनिः अस्ति। एवञ्च तत् कार्यं प्रति एतदेव कारणम् इति लोकः चिन्तयति।
विचारे कृते अयम् इत्युक्ते ध्वनिः कारणं भवितुं नार्हति, तस्य योग्यता नास्ति। तर्हि मध्ये कश्चन शब्दब्रह्म स एव किञ्चित् अभिव्यज्य स एव किं जनयति, अस्माकम् एतद् गोपदार्थविषयकबोधं जनयन्ति। एवञ्च स्फुटति अर्थः नाम गोरूपः अर्थः स्फुटति, बोधविषयी भवति। केन? अनेन इति कारणात् अस्य किं नाम स्फोटः। एवञ्च बोधविषयीभवनानुकूलः, बोधविषयीभवने इत्युक्ते बोधविषयीभवनं कुत्र विद्यते? गोपदार्थे विद्यते। बोधविषयीभवनत्वविशिष्टगोपदार्थं प्रति तत्र बोधविषयीभवनं प्रति करणं किं विद्यते? इदमेव शब्दब्रह्म विद्यते इति कारणात् तस्य स्फुटति अर्थः अनेन इति कारणात् अस्य स्फोटः इति नाम। एवं तृतीया अथवा अस्माद्वा पञ्चमी वा। एवञ्च तृतीया पक्षे करणे प्रत्ययः, पञ्चमी पक्षे अपादाने। स्फुटत्यर्थः अनेन इति स्फोटः, स्फुटति अर्थः अस्मात् इति वा स्फोटः। करणे अपादानेव कः प्रत्ययः? अकर्तरि चकारके संज्ञायाम् इति घञ् साधुः स्फुट् धातुः घञ् प्रत्ययः, गकारस्य लशको अतद्धिते इति संज्ञा। इदानीं स्फुट् तावत् घञ् तावत् कृत् प्रत्ययः, तदानीं घञ् इत्यत्र नकारस्य हलन्त्यम् इति संज्ञा आ इति अवशिष्यते। स्फुट् आ। इदानीम् अयं कीदृशः प्रत्ययः? तत्र आर्धधातुकप्रत्ययः तन्न तत्र सार्वधातुक आर्धधातुकयोः पुगन्तलघूपदस्य च सूत्रमेतत् पुगन्तलघूपदस्य च इति सूत्रेण आर्धधातुकप्रत्ययः विद्यते घञ्। स्फुट् इति लघु अस्ति, उपधा लघु अस्ति। उपधा नाम अन्त्यात् पूर्वः वर्णः, सः कः? स्फुट् इत्यत्र उकारः उपधा, अतः तस्य गुणः। तर्हि स्फोट घञ् इत्यत्र आ अवशिष्यते, स्फोटः इति शब्दस्य तत्र स्फुटधात्वर्थः यः बोधः, तादृशबोधं प्रति यत् करणं तस्य करणस्य स्फोटः बोधकारणम् अथवा बोध अपादानम् इत्यर्थः। स एव स्फोटः तदर्थनिरूपित तत्तच्छक्तिमान्। किञ्च पश्यतु, लोकः किम् अवगच्छति? गौः इत्युक्ते इदानीं प्रयोजकः कश्चन वृद्धः अस्ति, कश्चन किं शिशुः अस्ति। वृद्धद्वयं, प्रयोजकवृद्धः प्रयोज्यवृद्धः। प्रयोजकवृद्धः प्रयोज्यवृद्धं युवानं प्रति गाम् आनय इति वदति। प्रयोजकवृद्धस्य मुखात् गामानय इति शब्दः, अथवा तदपि मास्तु गौः इति वदति। पदं स्वीकुर्मः, गौः इति वदति। तं शब्दं प्रयोज्यवृद्धः अपि शृणोति, शिशुः अपि शृणोति। किञ्चित् कालानन्तरं सः प्रयोज्यवृद्धः किं कञ्चन पशुम् आनयति एकवारं। तर्हि अस्य शिशोः कीदृशं ज्ञानं विद्यते? गौः इत्यस्य अस्य पदार्थस्य पशुपदार्थस्य च कोऽपि सम्बन्धः अस्ति वा इति प्रथमं। तदनन्तरं द्वितीयदिने अपि अन्यं प्रति गौः इति वदति, सोऽपि गां पशुम् आनयति। तर्हि अयं किं चिन्तयति? गौः इति ध्वनिः विद्यते किल, तस्य ध्वनेः पशुपदार्थस्य च मध्ये सम्बन्धः विद्यते। कः सम्बन्धः? यदा यदा गौः इति पदम् इति ध्वनिः उच्चार्यते तदा तदा पशुविषयकबोधः भवेत्। एवञ्च पशुविषयकबोधं प्रति
किं कारणं गौः इति ध्वनिः कारणं गौः इति ध्वनेः पशुपदार्थस्य च कः सम्बन्धः इति पृष्टे पशुविषयकबोधजनकत्वसम्बन्धः इति कः स्वीकरोति शिशुः स्वीकरोति एवमेव सर्वेषामपि एवमेव इदानीं किं वदति वस्तुतः पशुनिरूपितसम्बन्धः कुत्र न घटते गौः इति पदे न घटते किं कारणं गौः इति तावत् संहत्य स्थितिः नास्ति உங்கள் 3 பேருக்கு நான் கொடுக்கணும் அவசியமாக இருக்குது 3 பேர் சேர்ந்து 3 பேர் சேரவே மாட்டேன்றான் எங்கே கொடுக்குறது இல்லையா ஏதோ ஒரு கதை வரும் அந்த மாதிரி சொத்து இவங்க தான் வரும் பாட்டி சொல்லை தட்டாதேன்னு ஒரு படம் அது மாதிரி வரும் 3 பேரும் இருக்கவே மாட்டேன்றா एवञ्च एतेषां त्रयाणां वस्तुतः किं नास्ति एतेषु त्रिषु अथवा अस्मिन् ध्वनौ गोपदार्थनिरूपिता शक्तिः नास्ति तर्हि गोपदार्थनिरूपिता शक्तिः पशुपदार्थनिरूपिता शक्तिः कुत्र अस्ति इति पृष्टे स्फोटे एव विद्यते एवञ्च शक्तिमान् कः इति पृष्टे स्फोटः एव स एव स्फोटः तत्तदर्थनिरूपित तत्तच्छक्तिमान् तत्तदर्थ पशुपदार्थनिरूपित शक्तिमान् तावत् स्फोटः कः स्फोटः गौः इत्यत्र अभिव्यक्तः यः स्फोटः स एव पशुपदार्थनिरूपित शक्तिमान् तदनन्तरं पटः इत्यत्र ओतप्रोत तन्तुमत् पदार्थनिरूपित शक्तिमान् स्फोटः कुत्र तन्तुः पटः इति शब्दः यदा उच्चार्यते तदानीम् अभिव्यक्तः स्फोटः एव तादृशशक्तिमान् अवगतं वा स एव स्फोटः तत्तदर्थनिरूपित तत्तच्छक्तिमान् कत्वादिविशिष्टवर्णातिरिक्तः पूर्वपूर्ववर्णानुभवसहचरित अन्त्यवर्णानुभवव्यङ्ग्यः अर्थप्रत्याजकः शब्दः इति यावत् शब्दः एव स्फोटः सः कथम् अस्ति कत्वादिविशिष्टवर्ण अतिरिक्तः कत्वविशिष्टः कः वर्णः स एव ध्वनिः अस्मिन् मते एवञ्च कत्वादिविशिष्टः यः ध्वनिः वर्णः इति विद्यते तदपेक्षया अतिरिक्तः कः सः स्फोटः स्फोटविषये पश्य स्मृतिविषये यथा वा अस्माभिः एकम् उक्तम् अनुभवः क्रमेण वस्तुतः गकारविषयक अनुभवः पृथक् औकारविषयः अनुभवः पृथक् विसर्गविषयकः अनुभवः पृथक् तर्हि त्रिभिः अनुभवैः त्रयः संस्काराः त्रिभिः संस्कारैः तिस्रः स्मृतयः इति अङ्गीकुर्मः तथापि स्मृतिः तावत् त्रित्वविशिष्टा एव त्रिविधा एव स्मृतिः स्यात् तिसृषु स्मृतिषु त्रयाणां गकार औकार विसर्गाणां पृथक् पृथक् एव विषयत्वम् इति न एकस्यामेव स्मृतौ त्रयाणाम् अपि आनयनं भवितुमर्हति तद्वत् गकारस्य ध्वनेः उच्चारणेन तत्र गकारस्फोटः अभिव्यज्यते तदनन्तरं तावत् औकारेण ध्वनिना औकारस्फोटः अभिव्यज्यते विसर्गेण विसर्गस्फोटः यद्यपि एतेषां त्रयाणां मेलनं न भवति एतैः त्रिभिः क्रमशः यः स्फोटः भवति तत्र तावत् पूर्वपूर्ववर्णसंस्कारसाहित्यम् उत्तरे इत्युक्ते विसर्गे तावत् साहित्यं भवति विसर्गस्य अनुभवः कदा भवति तृतीयक्षणे विसर्गस्य अनुभवः विसर्ग अनुभवजन्यस्य स्फोटस्य अभिव्यक्तिः विसर्ग अनुभवजन्य स्फोटस्य अभिव्यक्तिः तावत् तृतीयक्षणे भवति तृतीयक्षणे यः विसर्गस्फोटः विद्यते तस्मिन् स्फोटे पूर्वपूर्ववर्ण अनुभवसहचरित अन्त्यवर्ण अनुभवव्यङ्ग्यः इदानीं मया इदानीं तावत् स्फोटपर्यन्तं गतम् इदानीम् अनुभवे एव अस्तु अनुभवः नाम अनुभवः कथम् इत्युक्ते अन्यः कश्चन उच्चारयति देवदत्तः उच्चारयति यज्ञदत्तः शृणोति तदानीं यज्ञदत्तस्य प्रथमं तावत् पूर्वः अनुभवः कः गकारविषयकः अनुभवः द्वितीयः अनुभवः औकारविषयकः अनुभवः तृतीयः विसर्गविषयकः अनुभवः विसर्गविषयकः अनुभवः यदा भवति तस्मिन् अनुभवे पूर्व अनुभवसाहित्यं विद्यते इति वदति
केवलं वर्णं यदि स्वीकुर्मः तदानीमेव किल दोषः अनुभवं यदि अनुभवः संस्कारः इत्येतत् सर्वं यदा स्वीकुर्मः तत्र एतेषां त्रयाणाम् इव मूणु पेर நேரடியாக அவ சேர மாட்டா நான் வேறு யாரோ ஏஜென்ட் மூலமாக வாசம் அந்த ஏஜென்ட் யாருன்னா அனுபவம்னு ஒன்று வச்சுக்கோ இல்லை ஸ்மிருதியை வச்சுக்கோ இல்லை நாம் கடைசியில் அடுத்தது மேலே போகும்போது ஸ்போட்டத்துக்கு போயிட போகிறோம் ஸ்மிருதி இல்லாமல் நேராக ஸ்போட்டத்துக்கு போயிட போகிறோம் அதுதான் விஷயம் एवञ्च पूर्वपूर्ववर्ण अनुभव सहचरित अन्त्यवर्ण अनुभवः कः विसर्गः तादृशे विसर्गेण यः व्यङ्ग्यः विद्यते स्फोटः व्यङ्ग्यः स एव किं भवति अर्थप्रत्याजकः पश्यतु ज्ञान इदानीं ग इत्यत्र ग इत्युक्ते स्फोटः गकारस्फोटः जातः किल तेन स्फोटेन अर्थ बोध प्रत्ययः न भवति अन्त्यः यः वर्णः तादृश अन्त्यवर्णेन यः अन्त्यवर्णस्य यः अनुभवः तादृश अनुभवेन यदा अन्त्यः तृतीयः स्फोटः अभिव्यज्यते तादृशस्फोटस्यैव किं भवति अर्थप्रत्यायनं प्रति शक्तिः तृतीयस्य स्फोटस्य अभिव्यक्तस्य स्फोटः अभिव्यज्यते दनडा विसर्गं न सन्देहः विसर्गसमये क्रमशः अस्फुटादिक्रमेणैव एकैव स्फोटः अभिव्यज्यते स्फुटादिक्रमेण स्फुटक्रमः प्रथमम् अस्फुटः भवति ग इत्युच्यते किञ्चित् स्फुटः किञ्चिदिव स्फुटः औ इत्युक्ते स्फुटतरः विसर्ग स्फुटतमः एवञ्च ग इत्युक्ते गकारेण गकारादिकाः ये अनेके शब्दाः गणेशः गौः गीर्वाणी इति सर्वेषामपि प्रथम उपस्थितिः औ इत्युक्ते गणेशस्य तावत् गणेश इति पदं तावत् गच्छति तद्वदेव गूगल् सर्च् सर्वत्र ग इत्युक्ते तावत् जि इति अस्माकं काण्टाक्ट् मध्ये यदस्ति तानि नाम तानि सर्वाणि आगच्छन्ति तदानीम् इ इत्युक्ते ऐ इत्यनेन द्वितीयवर्णेन साकम् एते सर्वेपि वर्णाः निवर्तन्ते तद्वदेव स्फुटस्फुटत्र तथा उक्तम् एवञ्च विसर्ग अनुभवेन यः स्फोटः व्यज्यते विसर्ग अनुभव व्यङ्ग्यः यः स्फोटः स एव अर्थप्रत्याजकः स एव वस्तुतः किं शब्दः किं कारणम् इत्युक्ते अर्थज्ञानं कस्मात् भवति शब्दात् भवति अन्यथा वदतु वयं किं वदामः अर्थज्ञानं कस्मात् भवति शब्दात् भवति इति वदामः तथा मास्तु अर्थज्ञानं यस्मात् भवति स एव शब्दः इति वक्तव्यः अर्थज्ञानं यस्मात् कस्मात् न भवति ध्वनेः न भवति एवञ्च ध्वनिः शब्दः नास्ति एवञ्च स्फोटः एव इत्येवं वक्तव्यम् इति यावत् तत्तदर्थनिष्ठविषयतानिरूपशक्तिमत्वं स्फोटत्वं स्फोटः शब्दः कः इत्युक्ते ब्रह्म शब्दब्रह्म एव स्फोटः तत्र स्फोटत्वं कुत्र विद्यते तत्तत् तर्हि पश्यतु कम्बुग्रीवादिमत् पदार्थनिरूपिता शक्तिः कस्मिन् स्फोटे भवति इति पश्यतु इदानीं दीर्घः दर्पणः विद्यते दर्पणः दीर्घः तत्र एकस्मिन् अंशे तावत् कश्चन सुरूपः तिष्ठति अन्यत्र कुरूपः तिष्ठति अन्यत्र गजः तिष्ठति अन्यत्र वानरः तिष्ठति दर्पणः यद्यपि एकः तत्र भिन्नभिन्न प्रतिबिम्बाः भवन्ति किमर्थं भिन्नभिन्नप्रतिबिम्बानां तावत् भिन्नभिन्नबिम्बाः एव कारणभूताः एवञ्च कारणं यादृशं विद्यते तदनुकूलमेव प्रतिबिम्बनमपि भवति तद् स्फोटः सर्वस्मिन्नपि लोके यद्यपि एकः तथापि यः स्फोटः गौः इति येभिः ध्वनिभिः अभिव्यक्तः तस्मिन् स्फोटे पशुपदार्थनिरूपिता शक्तिः विद्यते पटः इत्यत्र यः स्फोटः विद्यते सोऽपि स्फोटः पटः इत्यत्र यः स्फोटः स एव स्फोटः पशुः घटः इत्यत्रापि एवञ्च सर्वपदार्थनिरूपिता शक्तिः सर्वत्र भवतु इत्युक्ते तथा न दर्पणः दीर्घः एव परन्तु प्रथम
पदे और फीट मोदल फीट प्रथमपदे सुरूपः तिष्ठति द्वितीयपदे कुरूपः तिष्ठति इत्युक्ते अभिव्यञ्जकः यादृशः तत्तदभिव्यञ्जकानुरोधेन तत्र अभिव्यक्तिः भवति तद्वत् येन ध्वनिना अथवा यैः ध्वनिभिः यः स्फोटः अभिव्यक्तः तस्मिन् स्फोटे तत्तत्पदार्थनिरूपिता शक्तिः अङ्गीकर्तव्या अन्यपदार्थनिरूपिता शक्तिः नाङ्गीकर्तव्या यद्यपि स्फोटः एकः तद् एवञ्च तत्तध्वनि व्यङ्ग्यत्वावच्छिन्नत्वेन रूपेण तस्य स्फोटस्य तत्तदर्थनिरूपितशक्तिमत्वम् अङ्गीकर्तव्यम् योचको तत्तदर्थनिष्ठविषयता इत्युक्ते गो पदार्थनिष्ठविषयता विद्यते किल तन्निरूपकशक्तिमत्वं तन्निरूपक अस्ति वा तन्निरूपितशक्तिमत्वं कुत्र तत्र स्फोटे तन्निरूपितशक्तिमत्वं कुत्र विद्यते शब्दब्रह्मणे विद्यते तदेव स्फोटत्वं निरूपक इत्युक्ते शक्तिमान् इत्यर्थः निरूपकः स्फोटः इति वक्तव्यं परन्तु निरूपित इत्येव साधुरः यतः स्फोटत्वम् इति उच्यते तद्दर्थ विषयता निरूपक तदपि भवतु निरूपकः स्फोटः सत्यं निरूपितत्वं तदपि भवतु इदानीम् एवमेव भवतु तत्तदर्थनिष्ठा विषयता निरूपक शक्तिमन्तं तदर्थविषयक विषयता निरूपिकाया शक्तिः तादृशशक्तिमत्वं स्फोटत्वं भवतु तत्तदर्थनिष्ठा विषयता तत्तदर्थे किं विद्यते विषयता विद्यते विषयता इत्युक्ते घटः इत्युक्ते घटपदजन्यबोधविषयता कुत्र विद्यते घटपदे घटपदार्थे विद्यते घटपदजन्यबोधविषयता कुत्र विद्यते घटपदार्थे विद्यते तदेव किं विद्यते तत्तदर्थनिष्ठविषयता तादृशविषयता निरूपक शक्तिः कुत्र विद्यते शब्दब्रह्मणि विद्यते निरूपकशक्तिमत्वं स्फोटत्वं न च शब्दस्य श्रोत्रेन्द्रियरूपप्रत्यक्षप्रमाणग्राह्यत्वात् श्रोत्रेण च वर्णातिरिक्तस्य शब्दस्य अनुभवाभावात् स्फोटासिद्धिः गौः तदनन्तरं वदामः एतत् परं तावत् स्फोटमध्ये वदति